ओम श्री गुरुभ्यो नमः। हरि ओम। षष्ठस्कन्धः। अथ श्रीमन्नारायणीयं द्वाविंशतितमं दशकम्। अजामिलोपाख्यानम्। अजामिलो नाम महीसुरः पुरा चरन् विबो धर्मपतान् गृहाश्रमी गुरोर्गिराकाननमेत्य दृष्टवान् सुदृष्टशीलाङ्कुलटां मदाकुलां स्वतः प्रशान्तोऽपि तदा हृताशयः स्वधर्ममुत्सृज्य तया समारमन् अधर्मकारी दशमी भवन् पुनः ददौ भवन्नाम युते सुते रतिम् समृत्युकाले यमराज किङ्करान् भयङ्करां रां स्त्रीनभिलक्षयन् भिया पुरा मनाक् त्वत्स्मृतिवासनाबलात् दुहावनारायण नामकं सुतम् दुराशयस्यापि तदा त्वनिर्गतत्वदीयनामाक्षरमात्रवैभवात् पुरोभिते पुरो पुरोभिते पुरोभिपेतुर्भवदीयपार्षदाः चतुर्भुजाः पीतपटा मनोरमाः अमुञ्च सम्पाश्य विकर्षतो भटान् विमुञ्चते तारुरुधुर्बलादमी निवारितास्ते च भवज्जनैस्तदा तदीयपापन्निखिलन्यवेदयन् भवन्तु पापानि कथन्तु निष्कृते कृतेऽपि भो दण्ड नमस्ति पण्डिताः न निष्कृतिः किंविदिता भवादृशाम् इति प्रभो त्वत्पुरुषा बभाषिरे श्रुतिस्मृतिभ्यां विहिता व्रतादयः पुनन्ति पापन्न लुनन्ति वासनाम् अनन्तसेवा तु निकृन्तति द्वयीम् इति प्रभो त्वत्पुरुषा बभाषिरे अनेन भोजन्म सहस्रकोटिभिः कृतेषु पापेष्वपि निष्कृतिः कृता यदनुग्रहीन्नाम नाम भयाकुलो हरेः इति प्रभो त्वत्पुरुषा बभाषिरे नृणाम बुद्ध्यापि मुकुन्द कीर्तनं दहत्यघौगान् महिमास्य तादृशः यथाग्निरेधांसि यथौषधं इति प्रभो त्वत्पुरुषा बभाषिरे इति रीतैर्याम्य भटैरपाश्रिते भवद्भटानां च गणे तिरोहिते भवत्स्मृतिं कञ्चन कालमाचरन् भवत्पदं प्रापि भवद्भटैरसौ स्वकिङ्करावेदन शङ्कितो यमः त्वदङ्घ्रिभक्तेषु न गम्यतामिति स्वकीयभृत्या न शिशिक्षुदुच्चकैः सदेव वातालयनाथ पाहि माम् इति श्रीमन्नारायणीये अजामिलोपाख्यानं नाम द्वाविंशतितमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ श्रीमन्नारायणीयं त्रयोविंशतितमं दशकं दक्षचरितं चित्रकेतूपाख्यानं च प्राचेतसस्तु भगवन्नपरो हि दक्षः त्वत्सेवनौ व्यधितसर्गविवृद्धिकामः आविर्बभूवि तदालसदष्टबाहुः तस्मै वरं दधितां च वधूमसिग्नीं तस्यात्मजास्त्वयुतमीश पुनः सहस्रं श्रीनारदस्य वचसा तव मार्गमापुः
नैकत्र वासमृषये समुमोच शापम् भक्तोत्थमस्त्विशिरनुग्रहमेव मेऽग्ने षष्ट्या ततो दुहितृभिः कुलौघान् दौहित्रसूनुरथ तस्य स विश्वरूपः त्वत्स्तोत्रवर्मितमजापयदिन्द्रमाजौ देवत्वदीयमहिमा खलु सर्वजैत्रः प्राक्षूरसेन विषये किल चित्रकेतुः पुत्राग्रही नृपतिरङ्गिरसः प्रभावात् लब्ध्वैकपुत्रमथ तत्र हते सपत्नी सङ्गैरमुह्य दवशस्तव माययासौ तन्नारदस्तु सममङ्गिरसा दयालुः सम्प्राप्य तावदुपदर्श्य सुतस्य जीवं कस्यास्मि पुत्र इति तस्य गिरा विमोहम् त्यक्त्वा त्वदर्चन विधौ नृपतिन्ययुङ्क्त स्तोत्रं च मन्त्रमपि नारदतोऽथ लब्ध्वा तोषाय शेषवपुषो ननु ते तपस्यन् विद्याधराधिपतितां सहित सप्तरात्रे लब्ध्वाप्यकुण्ठमतिरन्वभजद्भवन्तम् तस्मै मृणालधवलेन सहस्रशीर्ष्णा रूपेण भद्रनुतिसिद्धगणावृतेन प्रादुर्भवन्नचिरतोऽनुतिभिः प्रसन्नः दत्त्वात्मतत्त्वमनुगृह्य तिरोदधात त्वद्भक्तमौलिरथसोऽपि च लक्ष्यलक्ष्यम् वर्षाणि हर्षुलमना भुवनेषु कामम् सङ्गापयन् गुणगणन् तव सुन्दरीभिः सङ्गातिरेकरहितो ललितं चचार अत्यन्तसङ्गविलयाय भवत्प्रणुन्नः नूनं स्वरूप्य गिरिमाप्य महत्समाजे निःशङ्कमङ्ककृतवल्लभमङ्गजारिं तं शङ्करं परिहसन्नु मयाभिषेपे निस्सम्भ्रमस्त्वयमयाचितशापमोक्षः वृत्रासुरत्वमुपगम्य सुरेन्द्रयोधि भक्त्यात्मतत्त्वकथनैः समरे विचित्रं शत्रोरपि भ्रममपास्य गतः पदन्ते त्वत्सेवनेन दितिरिन्द्रवधोद्यतापि तान् प्रत्यतेन्द्र सुहृदो मरुतोऽभिलेभे दुष्टाशये शुभदैव भवन्निषेवा तत्तादृशस्त्वमवमां पवनालयेश इति श्रीमन्नारायणीये दक्षचरितं चित्रकेतूपाख्यानं चेति त्रयोविंशतितमं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते